ञ्जनेय सुप्रभातम् अञ्जना सुप्रजा वीरा पूर्वा सञ्जा प्रवर्तते उत्तिष्ठ हनुमद् देव कर्तव्यम् नैव माह्निकम् उत्तिष्ठोत्तिष्ठ स उत्तिष्ठ रघुसेवक उत्तिष्ठ हनुमद् ब्रह्मान् त्रैलोक्यम् मङ्गलम् कुरु सीता मनस्सु गनोदन श्रीरामदूत कृत क्रुता कृत्य कृतार्ध जन्मन् चार्वटर सुक्ति सुमौक्तिकात्मन् श्रीमारुतात्मज विभो तव सुप्रभातम् तव सुप्रभातमिदमञ्जनात्मज भवतु प्रियङ्कर सुमत्स विधि शङ्करेन्द्र सुर वन्दित तरुणार्कवर्णनि भवक्त्र दीप्तिका वाल्मीकिमुख्य सुमपास्य सन्ध्याम् आत्मान्तरात्मकमलानि मनोहराणि आदाय प्रसन्नां। प्रसन्ना रक्षापदोज्य हनुमान् तव सुप्रभातम् सञ्जीव पर्वतमनेन महौषधीकम् आनीय लक्ष्मण मधां स्म सचेतनम् त्वं सञ्जीवयाद्य तव भक्त जनम् विमूढम् श्रीमारुतात्मज विभो तव सुप्रभातम् पञ्चाननाब्ज भवषण्मुख वास त्वज्जन्म मूल निबुधां स्तुवन्ति सीतापतिर्वसति सादर बुद्धिमारात् ओङ्कार नाम हनुमान् तव सुप्रभातम् स्वामिन्नशोकवन भञ्जन पाटवम् ते नूनं प्रभञ्जन सुतत्वमभिव्यनक्ति मत्वापभञ्जन कृते त्वरितम् प्रसीद श्री वि तव सुप्रभातम् शास्त्रोक्त सुस्वरविदा मधुर गायत्यनन्त तव रामनोऽपि भाषा समग्र रमणीय तयोपपन्नम् श्रीरामदास हनुमान् तव सुप्रभातम् त्वब्रह्मचर्य स्खलितम् वदन्ति योगासनेषु तव पाटवमद्वितीयम् नक्षत्र मार्ग गमनम् तव सिद्धि साक्ष्यम् श्री मारुतात्मज वि भो तव सुप्रभातम् नेदिष्ट पुष्करिणी काप्लव निर्मलाङ्गेयोद्दिन सकल भक्त वरेण्य वर्ग द्वारे वसन्ति भवदाह्वयनादयुक्ता श्रीमारुतात्मजवि भो तव सुप्रभातम् मध्वं स निमिता पुरुष स्त्रियश्च ఆ బాల వృద్ధ మదతే స్మరణై కనిష్ట తద్స దాస చ రవధి దాస దాస శ్రీమారుత విభో తమ సుప్రభాత శ్రీరామ సేవక దయాది గుణామృతాబ్దే హే మా సకల లోక లోకై సమస్త కూల జైర పూజితాంగ్రే श्रीमारुतात्मजवि भो तव सुप्रभातम् ते गोष्पदम् जल निधिर्म स काश्च नैच्छा मां तारय प्रचुर संस्कृति वारि रासे मे भञ्जया जदनुजोपम दुष्कृतानि श्रीमारुतात्मजवि भो तव सुप्रभातम् ओङ्कार नाम हनुमान् वरदाञ्जनेय सीता गणादि समना प्रणता त्रिहारिन् भो भो दयार्द्र शरणागत पालि श्री मारुतात्मज जि तव सुप्रभातम् कन्दर्पकोटि सम सुन्दर मूर्ते गीतादिसार परिपूर्ण रसानुविद्धा कल्याण निर्मल गुणा శ్రీమారుతత్మ విభో తవ సు ప్రభాతం సిద్ధ్యష్టం భవద్ధీన మేయ శక్ రుద్రాంశ సంభవ తపోదన దివ్యమూర్తే రామాి సేవ పరిస్ఫుట భక్తి భావ శ్రీమారుతత్మజ విభో తవ సు భక్తి స్వరు నిరవద్య గుణైక సింధో ಸಂಸಾರ ಸಾಗರ ಸಮೈಕ ಸೇತೋ ವೇದಾಂತ ವೇದ್ಯಜ ವೈಭವ ಭಕ್ತ ಭೋಜ್ಯ ಶ್ರೀಮರುತ್ಮಜ ವಿಭೋ ತವ ಸು ಪ್ರಭಾತ ಸೌಗಂಧಿ ಕಾಹರಣ ಕೇಲಿ ಸಗತ ನಿಜ ಊಪ ಮದರ್ಶಯಸ್ತ ಮಹಿಂಚ ದರ್ಶಯ ಯಥ ಚ್ರಜಾ ీమారుత జి భో తవ సుప్రభాతం ప్రభాతం త్వభ్రాతరం సమభివందీమ సేనం త్వభ్రాతృకేతన మద తమం సకర్ద పటం సమలం కురుమారుతత్మజ విభో తమ సుప్రభాత సీత సహ లక్ష్మణేన స్వాంతే తవ भवान् हृदये मदीये तिष्ठेद्य द्विगुणितः कुशली भवेयम् श्रीमारुतात्मज विभो तव सुप्रभातम् नव व्याकरण प्राज्ञ जगत् प्राण प्रियात्मजा नमानानन्दामलाकारा सुप्रभातमिदं तव ओङ्कार नाम हनुमद्भर सुप्रभातम् ये मानवाम् प्रतिदिनम् पठितुम् प्रवृत्ताम् तेषाम् प्रभात समये स्मृतिरङ्गभाजाम् प्रज्ञाम् परार्ध सुलभाम् परमाम् प्रसूते आञ्जनेय स्तोत्रम् करुणा वरुणा विधुता किल ता पर्व विभो भक्तिनि भक्तिनिधे विजयी भव मारुतस्तनया मरुतस्तनया सुदुदारमते जनताभिमता लिखदा नरतात् परदेवतया गधिता निगमय हनुमत्प्रमणो न परम् भजते रणवीर कपि स तपोदनिनः विधि विष्णु शिवात्मकदा मनिदे नहि नास्ति मही वलये सदृशः पवमान सुतान्न परङ्कलये हरिवीर भयङ्कर पापहर रघुरामपदाम्बुज भक्तवर पवमान कुमार कपीस विभो वरद करुणानिलयम् निलयम् चारु मुकाम् प्रणमामि विभो परिपालय माम् सुमुखम् सुहृदम् सुलभम् सुखदम् क्षेत्रं च सुधीर ममोगमरम् हनुमन्तमिमम् व्यपाय परं वायुपुत्रं ननादो न नादः सदा रामदूतम् स्मरामि स्मरामि विभो मारुते त्वं प्रसीद प्रसीद प्रियम् आञ्जनेयं प्रयश्च प्रयश्च श्री आञ्जनेय प्रपत्ति मनोजवम् मारुत तुल्य वेगम् बुद्धिमतं वरिष्ठम् वातात्मजं वानर यूद मुख्यम् श्रीराम दूतम् शिरसा न मामि योगासनस्थित निर्निद्र निश्चल पात चित्त भव्यैरलङ्कृत तलौ ते मारुतेद्य शरणौ शरणं प्रपद्ये भ्रात्रा मम चाप्पल राम नाम्ना गुरुवरेण ममोपदेष्ट आत्मो धृतिं प्रति यदा निदर्शितौ ते देवाञ्जनेय शरणौ सरना। शरणं प्रपद्ये वायुपुत्राय भक्ताग्रमस्तकाभरणाङ्ग्रये मङ्गलानाम् निवासाय आञ्जनेयाय मङ्गलम् మరిన్ని అప్డేట్స్ కోసం మా యూట్యూబ్ ఛానల్ చేయడం మర్చిపోకండి సబ్స్క్రైబ్ చేసేటప్పుడు పక్కనే ఉన్న గంట సింబల్ ను నొక్కి యాక్టివేట్ చేసుకోండి ఆల్రెడీ సబ్స్క్రైబ్ చేసిన వాళ్ళు కూడా దయచేసి బెల్ బటన్ ను యాక్టివేట్ చేసుకోండి